जय गुरुदत्ता जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जगदुत्पत्तिकर्ते च स्थितिसंहारहेतवे भवपादविमुक्ताय दत्तात्रीय नमोस्तु ते जराजन्मविनाशाय देहशुद्धिकराय च भवपासविमुक्ताय दत्तात्रेय नमोस्तु ते कर्पूरकान्तिदेहाय ब्रह्ममूर्तिधराय च वेदशास्त्रपरिज्ञाय दत्तात्रेय नमोस्तु ते ह्रस्वदीर्घकृशस्थूला नामगोत्रविवर्जिता पञ्चभूतकदीप्ताय दत्तात्रेय नमोस्तु ते यज्ञभोक्त्रे च यज्ञाय यज्ञरूपधराय च यज्ञप्रियाय सिद्धाय दत्तात्रेय नमोऽस्तु ते अतो ब्रह्महरिर्मध्येप्यन्ते दिवसदाशिवः मूर्तित्रयस्वरूपाय दत्तात्रे दिगम्बराय दिव्याय दिव्यरूपधराय च सदोधितपरब्रह्म दत्तात्रेय नमोऽस्तु ते झिम्भुत्वीपि महाक्षेत्रे मातापुरनिवासिने जय मां वसतां देवा दत्तात्रेय नमोऽस्तु ते भिक्षाटनं गृहे ग्रामे पात्रं हे ममयं करे स्वाधुमयी भिक्षा दत्तात्रेय नमोऽस्तु ते अवधूतसदानन्दा परब्रह्मस्वरूपिणे विदेहदेहरूपाय दत्तात्रेय नमोऽस्तु ते सत्यरूपसदाचारा सत्यधर्मपरायणा सत्याश्रयपरोक्षाय दत्तात्रेय नमोऽस्तु ते शूलहस्तगदापाणि वनमाला यज्ञसूत्रधरा ब्रह्मन् दत्तात्रेय नमोस्तु ते क्षराक्षरस्वरूपाय परात्परतराय च दत्तमुक्तिपरं स्तोत्रं दत्तात्रेय नमोऽस्तु ते दत्तविद्याय लक्ष्मी सा दत्तस्यात्मस्वरूपिणी गुणनिर्गुणरूपाय दत्तात्रेय नमोस्तु ते ब्रह्मज्ञानमयी मुद्रा वस्त्रमाकाशभूतले प्रज्ञानघनबोधाय दत्तात्रेय नमोस्तु ते शत्रुनाशकरं स्तोत्रम् ज्ञानविज्ञानदायकं सर्वपापप्रशमनं दत्तात्रेय नमोऽस्तु ते इदं स्तोत्रं महदिव्यं दत्तप्रत्यक्षकारकं दत्तात्रेयप्रसादाच्च नारदेन प्रकीर्तितम् इति श्री నారదకృత దత్తాత్రేయ స్తోత్రం సంపూర్ణం నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి